बलाः। प्रभुर्विभूभूतनादो भूतात्मा भुवनेश्वराः। भूता भव्यो भवितात्मा भूतानादः कर्णः शिवा। शरण्या कमलानादो ननदानो नन्दवर्धनाः। वरेण्यो वरदो योगिसु संयुक्तप्रकाशका। वाक्प्रणा परमा प्राणा प्रीतात्मा प्रियतः प्रिया। नया सहस्रपत्सदुर्दिव्या कुण्डलो मण्डिताः। अयङ्गाधरिधीरात्मा प्रचेता वायुवाहनः। समहिता मतिनिर्धता विधता कृतमङ्गलाः। कपर्दी कपलाकृद्रुद्रा सुमना धर्मवत्सलाः। समयुक्तो विमुक्तात्मा कृतात्मा कृतनंवराः। अविचिन्त्य वपुः श्रेष्ठो मत्ययोगी महेश्वरः। कण्ठाकमधिरद्धित्यो नित्यात्मा निरकुला। कामकारुणिककर्तार्थ कमलाकारबोधनः। सप्तासप्तिरच्चितात्यां महाकारुणिक उत्तमा। सञ्जीवनो जीवनादो जयो जीवो जगत्पतिः। अयुक्तो विश्वनिलयः संविभागी बृहस्ध्वजाः। वृक्षापिः कलपकर्ता कल्पान्तकारुणो रविः। एकाकरतता मौनी सुरतो रतिनां वरः। सक्रदो धनुरस्ममिली तेजोरस्विरिभावसूः। दिव्याकृद्दीनकृद्देवो देवादेवो दिव्यस्पतिः। दीननाथो हरो होता दिव्यबाहुरदिवाकरः। यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परवनः। परापरज्ञानस्तरनिरधुमली मनोहरः। प्रज्ञानः प्रज्ञपतिः सूर्यः सविता विष्णुरमन्। सदा गतिरगन्धवहो विहितो विधिरासुगः। पटिङ्गा पटङ्गास्तुवन्निरगङ्गो विहङ्गो वरः। हर्व्यासवो हरिस्तास्वका हरिदासवो जगत्प्रियः। त्र्यम्बकः सर्वदामनो भावितात्माभिसंवरगः। आलोक्रीलोकनाथो लोकालोकनन्तमस्कृतः। कालः कल्पान्तकावहिंस्पतः सम्प्रातापनः। विरोचनो विरूपाक्षा सहस्राक्षा पुरन्दरः। सहस्ररमिरो मिहिरो विविधाम्बरभूषणः। खगः पटर्दनो धन्यो अयगो वागदीश्वरः। श्रीमानशिशिरो वाग्मी श्रीपति श्रीनिकेतनः। श्रीकण्ठः श्रीधरः श्रीमन् श्रीनिवासो वासुप्रदः। कामाकारी महामायो महोग्रो विदितामयः। तीर्थाक्रियावन् सुनयो विभक्तो भक्तवत्सलः। कृतिः क्रीतिकारो नित्य कुण्डली कवचप्रतिः। हिरण्यरेतः सप्तास्व प्रयातात्मा प्रणातपः। बुद्धिमानामरश्रेष्ठो रोचिस्नुः पकसाननः। समुद्रो धनदो दाता मन्दाता कस्मलापः। तमोघ्नो ध्वान्तता महिरिहोतो नत्खरो न गुह। पशुमान् प्रयतानन्दो भूतेश श्रीमतं वरः। नित्योदितो नित्यरतः सुरेश सुरपूजितः। अजितो विजितो जेता जङ्गमस्थवक्रमकः। जीवानन्दो नित्यगामी विजेता विजयप्रदः। जीवनादो नित्यगामी विजेता विजयप्रदः। परज्ञानोऽग्निस्थितः स्थेयस्थविरोधः निरञ्जनः। प्रद्योतनोरतारूढः सर्वलोकप्रकाशकः। ध्रुवो मेऽसि महावीर्यो हंस संसारतारकः। सृष्टिकर्ता क्रिया हेतुमारिताण्डो मारुतां पतिः। मरुत्वान्तः सत्त्वस्ता भागो भर्गोर्यमा कपिः। वरुणेशो जगन्नाटः कृत्कृत्यो सुलोचनः। विवस्वान् भानुमान् कार्य कारणस्तेजसं निधिः। असङ्गगामि तिग्मां सुर्गाहर्मां सूरदीप्तादितिः। सहस्रदिद्धित्रिबृन्दा सहस्रां सुर्वदीवाकरः। गबाहिस्त्मान् दिदिस्त्मान् सर्गी मणिकुलयदयुतिः। भास्करः सूर्यकार्यज्ञा सर्वयज्ञास्ति स्नादितिः। सूरज्येष्ठः सुरपतिर्भुज्नो वचसम्पतिः। तेजो निधिर्भ्रतेजा बृहत्कीर्तिर्बृहस्पतिः। अहिं मनुजोरितो धीमानामुक्ता कीर्तिवरदनः। महावैद्यो गणापतिधरणेशो गणनायकः। तीव्रप्राता प्रणस्तापि तापनो विश्वतापनः। कार्तास्वरो हृषीकेशः पद्मानन्दोतिनादितः। पद्मनाभो मृहतारः स्थितिमान् केतुमान्नाभः। अनाद्यन्तोच्युतो विश्वो विश्वमित्रो गृहन्निर्वरात्। आमुक्ता कावचो वग्मी कङ्कुनी विश्वभावनः। अनिमित्ता गतिः श्रेष्ठा शरण्य सर्वतोमुखः। विगाहि वेणुसारः समायुक्त समाकृतः। धर्मकेतुर्धर्ममरतिः संहर्ता संयनो यमः। प्रणतार्तिहारो वायुः सिद्धकार्यो जनेश्वरः। नभो विज्ञानहस्तयः सवितात्मा मनोहरः। हारिहरिर्हरो वयुर्थु कालानलाद्युतिः। सुखासेव्यो महातेजा जगतात्मेककारणम्। महेन्द्रो विष्णुतु स्तोत्रं स्तुतिः प्रभाकरः। सहस्रकारायुष्मान् सुखदा सुखी। व्याधिहा सुखदा सुखं कल्याणः कलताम्बरः। आरोग्यकारणं सिद्धिर्दिव्यदिर्बृहस्पतिः। हिरण्येरेत आरोग्यं विद्वान् भ्रन्दो बुद्धमहान्। प्राण्वान् धृतमान् घर्मो घर्मकर्ता रुचिप्रदः। सर्वप्रियः सर्वसनः सर्वशत्रुविनाशनः। प्रांसुर्विद्युतो ननो द्योतो सहस्रकिरणः कृती। केयूरीभुः सन्धोऽप्सि भषितो भशनो नलः। सरण्यातीतारोहोत खद्योतः खगनास्थनः। सर्वद्योतो भवद्योत सर्वद्युत्कारो मतः। कल्याणः कल्याणकारः कल्यः कल्याकरः कविः। कल्याणकृत्कैवल्यपुः सर्वकल्याणभाजनम्। शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रसमं प्रियः। उदारकर्मा सुनयः सुवर्चावकश्चो जीवः। वर्चस्वी वर्चसामिस्त्रालोकेशो वसानुगः तेजस्वी सुयसावस्ममी वर्णध्यक्षो बलिप्रियः। यशस्वी तेजनो निलयस्तेजस्वी प्रकृतिस्थाः कस्कः। शीघ्रागतिर्सगुगतिमान् कागः। गोपतिर्ग्राहदेवेशो गोमान् केह प्रभाजनः। जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः। सर्वसाक्षी योगनित्यो नभस्वानुसुरान्तकः। रक्षोघ्नो विष्णुसामनः क्रीतिसुमनः प्रियः। मरीचिमालिसुमातिः कृताभिख्या विशेषकः। शिष्टाचरः शुभाकारः स्वचाराचारतत्परः। मन्दारो मातरो वेणुः क्षुद्धापक्षमपत्तिरुगुहुरुः। सुविष्टो विशिष्टात्मा विद्ययो ज्ञानशोभनः। महाश्वेतः प्रियो ज्ञानः संसागो मोक्षदायकः। सर्ववेदप्रगीतात्मा सर्ववेदालयो महान्। वेदमूर्ति चतुर्वेदो वेदभृद्वेदपकरः। क्रियावानि सातो जिष्णुवर्यं सर्वं प्रदः। व्रतचारी व्रताधारो लोकबन्धुरुलाकृतः। अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयाः। आकारो भूषणो भूष्यो भूषणुर्भुवनपूजितः। चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः। वाग्मिं पतिर्माहभूः प्रकृत्विकृतगुणः। अन्धकारापः श्रेष्ठो युगावर्तो युगाधिकृताः। अप्रमेया सदा योगी निराहङ्कारतस्वरः। शुभाप्रदः शुभासाष्टा शुभकर्मा शुभप्रदः। सत्यवान् श्रुतिमानुच्चैरनकारो वृद्धिदो नलः। बालभृद्बालदो बन्धुमर्तिमान् बलिनां वरः। अनङ्गो नागरजेन्द्रः पद्मयो निर्गणेश्वरः। संवत्सरारतिन्नेता कलाचक्राप्रवर्ताकः। पद्मेक्षणः पद्मयोनिः प्रभावानामरः प्रभुः। सुमूर्ति सुमति सोमो गोविन्दो जगदादिजः। पीतवासा कृणावासा दिग्वासा त्विदिग्रतिः। अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः। शक्तिमान् जलदुग्भ्रवं मोक्षस्य हेतुरन्यो निजः। सर्वदर्शी जितादर्शो दुःस्वप्नसुबन्धसः। माङ्गल्यकर्ता तरन्निर्वेगं क्षमादापः सप्तक्सारो। महामन्त्रो विशाखो यज्ञप्रियः। विश्वकर्मा महाशक्ति द्युतिरीशो विहङ्गमः। विकक्षणो दक्ष इन्द्र प्रत्यूषः प्रियदर्शनः। अखिन्नो वेदनिलयो वेदाविद्येतसायः। प्रभाकरो जितारूपिः सुजनोऽरुणशारदिः। कुनासी सुरता स्कन्दो महितो भीमतो गुरुः। ग्रहाराजो ग्रहपतिर्ग्रहन्नस्क सत्रमण्डलः। भास्करः सतानन्दो नन्दनो नरवाहनः। मङ्गलोता मङ्गलवान् मङ्गल्यो मङ्गलावः। मङ्गल्यचारुचारितः सीर्णः सर्वव्रताव्रतिः। चतुर्मुखा पद्ममाली पुतात्मा प्रणतार्थिताः। अकिङ्कणः सतावीसो निर्गुणो गुणवाचुचिः। सम्पूर्णः पुण्डरीकाक्षो विद्ययो योगतात्परः। सहस्रं सुकृतं मातिः सर्वज्ञः सुमति सुवाक्। सुवाहनो मालदामा कृताहारो हरिप्रिय। मुनयः। ब्रह्मा प्रचेताः प्रतिथा प्रयातत्मा स्थिरामकः। सतविन्दुः सतामुखो गर्वियन्दालप्रभः। धीरो महत्तरो विप्र पुराण पुरुषोत्तमः। विद्याराजिदारराजो हि विद्यावान् भूतिदः स्थितः। अनिरेद्यस्यावपुः श्रीमान् विपापमा बहुमङ्गलाः। स्वस्थिता सुरता स्वर्णो मोक्षदो बलिकेतनः। निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः। दयालुः सूक्ष्ममतिः सन्ति क्षेष्मक्षेमतिप्रियः। बुधारो भूपति वक्ता पवित्रात्मा त्रिलोचनः। महावराह प्रिया कृताता भोक्ता भयप्रदः। चक्रवर्ती धृतिकरः सम्पूर्णोता महेश्वरः। चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः। विचित्रार्था एकाकी सप्तसप्ति परात्परः। सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः। निष्कलः पुष्कलो विभुवर्सुमान् वास्वाप्रियः पशुमान्। वासवस्वामि वशुद्धामा वासुप्रदः। बलावान् ज्ञानवांस्थविमो निकरस्थिरु संस्थितः। शङ्कलपयो निधाक्र भगद्वान् कारणः पः। नीलकण्ठो धनाध्यक्षो सकातुर्वेदप्रियं वदः। वसत्कारोद्धगाता होता स्वाहाकारो हुताहुतिः। जनार्दनो जनानन्दो नरो नारायणो मुग्धा। सन्देनाशनो वायुर्ध्वनि शूरनामस्कृतः। विग्रही विमुलो बिन्दुविस्को विमलाद्युतिद्युतिमान् द्योतनो विद्युविद्यवान् विदितो बलिः। घर्मदो हिमदोहासः कृष्णावर्त्मा सुजीतः। सावित्री भावितो राजा विश्वामित्रो घृणी विराट्। सप्तार्ची सप्ततरुङ्गः सप्तलोकनमस्कृतः। सम्पूर्णोता जगन्नाद सुमना शोभनप्रियः। सर्वात्मा सर्वकृत्स्थितिः सप्तिमान् सप्तमी प्रियः। सुमेधा मेदिको मेद्यो मेधावी मधुसूदनः। अनिगीरः पटिकालाज्ञो धूमाकाकेतुसुकेतनः। सुखी सुखप्रदा सौख्यं कामी कृन्तिप्रियो मुनिः। सन्तापनः सन्तपाना तापस्पान्तपासम्पतिः। उमापतिः सहस्रं सुप्रियकारी प्रियङ्करः। आनन्दिरूपो दिजितो रत्नकान्तिप्रभामयः। जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमः दलः। एकाकृतातनानः स्वर्णरातन सर्वसारिदक्रीनीरालम्बो गगनाङ्गो। धर्मकर्म प्रभुवकृत् धर्मात्मा कर्माणं साक्षी प्रयत्याक्ष परमेश्वरः। मेरुसेवी सुमेधावी मेरुरक्षोकारो महान्। आधारभूतोरमित्मांस्था च दन्दान्याकृतिः। पापासन्तापराहृता चामनोवानचित्तायकः। रोगाहर्ता राज्यदायी रमणीया गुणोनिः। कालत्रयान्तरूपो मुनिवृन्दानमस्कृतः। सन्ध्यारागायकः सिद्धः सन्ध्यावन्दवनद्दितः। सामराज्यादाननिरतः समाराधा। विश्वाजित् विश्वजित्कर्ता विश्वात्मा विश्वतोमुखा। विश्वेश्वरो विश्वयोनिः नित्यात्मा जितेन्द्रियाः। कलाहृस्या कलाकर्ता कलाः कलनाशना। महायोगी महाबुद्धि महात्मा सुमहाबलाः। प्रभुर्विभूभूतनादो भूतात्मा भुवनेश्वराः। भूता भव्यो भवितात्मा भूतानादः कर्णः शिवा। शरण्या कमलानादो ननदानो नन्दवर्धनाः। वरेण्यो वरदो योगिसु संयुक्तप्रकाशका। वाक्प्रणा परमा प्राणा प्रीतात्मा प्रियतः प्रिया। नया सहस्रपत्सदुर्दिव्या कुण्डलो मण्डिताः। अयङ्गाधरिधीरात्मा प्रचेता वायुवाहनः। समहिता मतिनिर्धता विधता कृतमङ्गलाः। कपर्दी कपलाकृद्रुद्रा सुमना धर्मवत्सलाः। समयुक्तो विमुक्तात्मा कृतात्मा कृतनंवराः। अविचिन्त्य वपुः श्रेष्ठो मत्ययोगी महेश्वरः। कण्ठाकमधिरद्धित्यो नित्यात्मा निरकुला। कामकारुणिककर्तार्थ कमलाकारबोधनः। सप्तासप्तिरच्चितात्यां महाकारुणिक उत्तमा। सञ्जीवनो जीवनादो जयो जीवो जगत्पतिः। अयुक्तो विश्वनिलयः संविभागी बृहस्ध्वजाः। वृक्षापिः कलपकर्ता कल्पान्तकारुणो रविः। एकाकरतता मौनी सुरतो रतिनां वरः। सक्रदो धनुरस्ममिली तेजोरस्विरिभावसूः। दिव्याकृद्दीनकृद्देवो देवादेवो दिव्यस्पतिः। दीननाथो हरो होता दिव्यबाहुरदिवाकरः। यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परवनः। परापरज्ञानस्तरनिरधुमली मनोहरः। प्रज्ञानः प्रज्ञपतिः सूर्यः सविता विष्णुरमन्। सदा गतिरगन्धवहो विहितो विधिरासुगः। पटिङ्गा पटङ्गास्तु वह्निरगङ्गो विहङ्गो वरः। हर्व्यासवो हरिस्तास्वका हरिदासवो जगत्प्रियः। त्र्यम्बकः सर्वदामनो भावितात्माभिसंवरगः। आलोक्रीलोकनाथो लोकालोकनन्तमस्कृतः। कालः कल्पान्तकावहिंस्पतः सम्प्रातापनः। विरोचनो विरूपाक्षा सहस्राक्षा पुरन्दरः। सहस्ररमिरो मिहिरो विविधाम्बरभूषणः। खगः पटर्दनो धन्यो अयगो वागदीश्वरः। श्रीमानशिशिरो वाग्मी श्रीपति श्रीनिकेतनः। श्रीकण्ठः श्रीधरः श्रीमन् श्रीनिवासो वासुप्रदः। कामाकारी महामायो महोग्रो विदितामयः। तीर्थाक्रियावन्सुनयो विभक्तो भक्तवत्सलः। कृतिः क्रीतिकारो नित्या कुण्डली कवचप्रतिः। हिरण्यरेतः सप्तास्वा प्रयातात्मा प्रणातपः। बुद्धिमानामरश्रेष्ठो रोचिस्नुः पकसाननः। समुद्रो धनदो दाता मन्दाता कस्मलापः। तमोघ्नो ध्वान्तता महिरिहोतो नत्करो न गुह। पशुमान् प्रयतानन्दो भूतेश श्रीमतं वरः। नित्योदितो नित्यरतः सुरेश सुरपूजितः। अजितो विजितो जेता जङ्गमस्थवक्रमकः। जीवानन्दो नित्यगामी विजेता विजयप्रदः। जीवनादो नित्यगामी विजेता विजयप्रदः। परज्ञानोऽग्निस्थितः स्थेयस्थविरोधः निरञ्जनः। प्रद्योतनोरतारूढः सर्वलोकप्रकाशकः। ध्रुवो मेऽसि महावीर्यो हंस संसारतारकः। सृष्टिकर्ता क्रिया हेतुमारिताण्डो मारुतां पतिः। मरुत्। सत्त्वान्तः सत्त्वस्ता भागो भर्गोर्यमा कपिः। वरुणेशो जगन्नाटः कृत्कृत्यो सुलोचनः। विवस्वान् भानुमान् कार्य कारणस्तेजसं निधिः। असङ्गगामितिग्मां सुर्गाहर्मां सूरदीप्तादितिः। सहस्रदिद्धित्रिबृन्दा सहस्रां सुर्वदीवाकरः। गबाहिस्त्मान् दिदिस्त्मान् सर्गी मणिकुलयदयुतिः। भास्करः सूर्यकार्यज्ञा सर्वयज्ञास्ति स्नादितिः। सूरज्येष्ठः सुरपतिर्भुज्नो वचसम्पतिः। तेजो निधिर्भ्रतेजा बृहत्कीर्तिर्बृहस्पतिः। अहिं मनुजोरितो धीमानामुक्ता कीर्तिवरदनः। महावैद्यो गणापतिधरणेशो गणनायकः। तीव्रप्राता प्रणस्तापि तापनो विश्वतापनः। कार्तास्वरो हृषीकेशः पद्मानन्दोतिनादितः। पद्मनाभो मृहतारः स्थितिमान् केतुमान्नाभः। अनाद्यन्तोऽच्युतो विश्वो विश्वमित्रो गृहन्निर्वरात्। आमुक्ता कावचो वग्मी कङ्कुनी विश्वभावनः। अनिमित्ता गतिः श्रेष्ठा शरण्यः सर्वतोमुखः। विगाहि वेणुसारः समायुक्त समाकृतः। धर्मकेतुर्धर्ममरतिः संहर्ता संयनो यमः। प्रणतार्तिहारो वायुः सिद्धकार्यो जनेश्वरः। नभो विज्ञानहस्तयः सवितात्मा मनोहरः। हरिहरिर्हरो वयुरुत्थु कालानलाद्युतिः। सुखासेव्यो महातेजा जगतात्मेककारणम्। महेन्द्रो विष्णुतु स्तोत्रं स्तुतिः प्रभाकरः। सहस्रकारायुष्मान् नरोष सुखदा सुखी। व्याधिहा सुखदा सुखं कल्याणः कलताम्बरः। आरोग्यकारणं सिद्धिर्दिव्यदिर्बृहस्पतिः। हिरण्येरेतारोग्यं विद्वान् भ्रन्दो बुद्धमहान्। प्राण्वान् धृतमान् घर्मो घर्मकर्ता रुचिप्रदः। सर्वप्रियः सर्वसनः सर्वशत्रुविनाशनः। प्रांसुर्विद्युतो ननो द्योतो सहस्रकिरणः कृती। केयूरीभुहसन्धोऽप्सि भषितो भशनो नलः। शरण्यातीतारोहोतः खद्योतः गगनास्थनः। सर्वद्योतो भवद्योतः सर्वद्युत्कारो मतः। कल्याणः कल्याणकारः कल्यः कल्याकरः कविः। कल्याणकृत् कैवल्यपुः सर्वकल्याणभाजनम्। शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमं प्रियः। उदारकर्मा सुनयः सुवर्चावकश्चोजिवः। वर्चस्वी वर्चसामिस्त्रालोकेशो वसानुगः तेजस्वी सुयसावस्ममी वर्णध्यक्षो बलिप्रियः। यशस्वी तेजनो निलयस्तेजस्वी प्रकृतिस्थाहकस्कः। शीघ्रागतिर्सगुगतिमान् कागः। गोपतिर्ग्राहदेवेशो गोमान्केह प्रभाजनः। जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः। सर्वसाक्षी योगनित्यो नभस्वानुसुरान्तकः। रक्षोघ्नो विष्णुसामनः क्रीतिसुमनः प्रियः। मरीचिमालिसुमातिः कृताभिज्ञा विशेषकः। शिष्टाचरः शुभाकारः स्वचाराचारतत्परः। मन्दारो मातरो वेणुः क्षुद्धापः क्षमपत्तिरुगुहुरुः। सुविष्टो विशिष्टात्मा विद्ययो ज्ञानशोभनः। महाश्वेतः प्रियो ज्ञानः संसागो मोक्षदायकः। सर्ववेदप्रगीतात्मा सर्ववेदालयो महान्। वेदमूर्ति चतुर्वेदो वेदभृद्वेदपकरः। क्रियावानिसातो जिष्णुवर्यं सर्वं प्रदः। व्रतचारी व्रताधारो लोकबन्धुरुलाकृतः। अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः। आकारो भूषणो भूष्यो भूषणुर्भुवनपूजितः। चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः। वाग्मिं पतिर्माहभूः प्रकृत्विकृतगुणः। अन्धकारापः श्रेष्ठो युगावर्तो युगाधिकृतः। अप्रमेया सदा योगी निराहङ्कारतस्वरः। शुभाप्रदः शुभासाष्टा शुभकर्मा शुभप्रदः। सत्यवान् श्रुतिमानुच्चैरनकारो वृद्धिदो नलः। बालभृद्बालदो बन्धुमर्तिमान् बलिनां वरः। अनङ्गो नागरजेन्द्रः पद्मयो निर्गणेश्वरः। संवत्सरारतिन्नेता कलाचक्राप्रवत्ताकः। पद्मेक्षणः पद्मयोनिः प्रभावानामरः प्रभुः। सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः। पीतवासा कृणावासा दिग्वासा त्विदिग्रतिः। अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः। शक्ति। श्रीमाञ्जलदुग्भ्रस्वं मोक्षस्य हेतुरन्यो निजः। सर्वदर्शी जितादर्शो दुःस्वप्नसुबन्धसः। माङ्गल्यकर्ता तरन्निर्वेगं क्षमादापः सप्तक्सारो। महामन्त्रो विशाखो यज्ञप्रियः। विश्वकर्मा महाशक्ति द्युतिरीशो विहङ्गमः। विकक्षणो दक्ष इन्द्र प्रत्यूषः प्रियदर्शनः। अखिन्नो वेदनिलयो वेदाविद्येतसायः। प्रभाकरो जितारूपिः सुजनोऽरुणशारदिः। कुनासी सुरता स्कन्दो महितो भीमतो गुरुः। ग्रहाराजो ग्रहपतिर्ग्रहन्नस्क सत्रमण्डलः। भास्करः सतानन्दो नन्दनो नरवाहनः। मङ्गलोता मङ्गलवान् मङ्गल्यो मङ्गलावः। मङ्गल्यचारुचारितः सीर्णः सर्वव्रताव्रतिः। चतुर्मुखा पद्ममाली पुतात्मा प्रणतार्थिताः। अकिङ्कणः सतावीसो निर्गुणो गुणवाचुचिः। सम्पूर्णः पुण्डरीकाक्षो विद्ययो योगतात्परः। सहस्रं सुकृतं मातिः सर्वज्ञः सुमति सुवाक्। सुवाहनो मालदामा कृताहारो हरिप्रियः। ब्रह्मा प्रचेता प्रतिथा प्रयातत्मा स्थिरामकः। सतविन्दुः सतामुखो गर्वियन्दालप्रभः। धीरो महत्तरो विप्र पुराण पुरुषोत्तमः। विद्याराजिदारराजो हि विद्यावान् भूतिदः स्थितः। अनिरेद्यस्यावपुः श्रीमान् विपापमा बहुमङ्गलः। स्वस्थिता सुरता स्वर्णो मोक्षदो बलिकेतनः। निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः। दयालुः सूक्ष्ममतिः सन्ति क्षेष्मक्षेमतिप्रियः। बुधारो भूपति वक्ता पवित्रात्मा त्रिलोचनः। महावराह प्रिया कृताता भोक्ता भयप्रदः। चक्रवर्ती धृतिकरः सम्पूर्णोता महेश्वरः। चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः। विचित्रार्था एकाकी सप्तसप्ति परात्परः। सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः। निष्कलः पुष्कलो विभुवर्सुमान् वास्वाप्रियः पशुमान्। वासवस्वामी वशुद्धामा वासुप्रदः। बलावान् ज्ञानवांस्थविमो निकरस्थिरु संस्थितः। शङ्कलपयोनिधाक्र भगत्। तद्वान् कारणः पः। नीलकण्ठो धनाध्यक्षो सकातुर्वेदप्रियं वदः। वसत्कारोद्धगाता होता स्वाहाकारो हुताहुतिः। जनार्दनो जनानन्दो नरो नारायणो मुग्धा। सन्देनाशनो वायुर्ध्वनि शूरनामस्कृतः। विग्रही विमुलो बिन्दुविस्को विमलाद्युतिद्युतिमान् द्योतनो विद्युविद्यवान् विदितो बलिः। घर्मदो हिमदोहासः कृष्णावर्त्मा सुजीतः। सावित्री भावितो राजा विश्वामित्रो घृणी विराट्। सप्तार्ची सप्ततरुङ्गः सप्तलोकनमस्कृतः। सम्पूर्णोता जगन्नाद सुमना शोभनप्रियः। सर्वात्मा सर्वकृत्स्थितिः सप्तिमान् सप्तमी प्रियः। सुमेधा मेदिको मेद्यो मेधावी मधुसूदनः। अनिगीरः पटिकालाज्ञो धूमाकाकेतुसुकेतनः। सुखी सुखप्रदा सौख्यं कामी कृन्तिप्रियो मुनिः। सन्तापनः सन्तपाना तापस्पान्तपासम्पतिः। उमापतिः सहस्रं सुप्रियकारी प्रियङ्करः। आनन्दिरूपो दिजितो रत्नकान्तिप्रभामयः। जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमः दलः। एकाकृतातनानः स्वर्णरातन सर्वसारिदक्रीनीरालम्बो गगनाङ्गो। धर्मकर्म प्रभो वकृत् धर्मात्मा कर्मानं साक्षी प्रयत्याक्ष परमेश्वरः। मेरुसेवी सुमेधावी मेरुरक्षोकारो महान्। आधारभूतोरमित्मांस्था च दन्दान्याकृतिः। पापासन्तापराहृता चामनोवानचित्तायकः। रोगाहर्ता राज्यदायी रमणीया गुणोनिः। कालत्रयान्तरूपो मुनिवृन्दानमस्कृतः। सन्ध्यारागायकः सिद्धः सन्ध्यावन्दवनद्दितः। सामराज्यादाननिरतः समाराध्यसमाश्रयः।